श्री जगदंबिकायै नमः। श्रीमद्देवी भागवत महापुराणम् नवमः स्कन्धः अथ त्रयस्त्रिंशोऽध्यायः। विभिन्न नरक कुंडों में जाने वाले पापियों तथा उनके पापों का वर्णन। धर्मराज उवाच। हरिसेवारता शुद्धो योगसिद्धो वृति सति तपस्वी ब्रह्मचारी च न याति नरकं ध्रुवम्। कटुवाचा बान्धवांश्च बललेपेन यो नरः दग्धान् करोति बलवान् वह्निकुण्डं प्रयाति सः। स्वगात्रलोममानाब्दं तत्र स्थित्वा हुतासने पशुयोनिमवाप्नोति रौद्रदग्धां त्रिजन्मनि। ब्राह्मणं त्रिषितं तप्तं क्षुधितं गृहमागतं न भोजयति यो मूढस्तप्तकुण्डं प्रयाति सः। तत्र तल्लोममानं च वर्षं स्थित्वा च दुःखदे तप्तस्थले वह्नितल्पे पक्षे च सप्तजन्मसु। रविवारे च संक्रांत्या ममायां श्राद्धवासरे वस्त्राणां क्षारसंयोगं करोति केवलं नरः। स याति क्षारकुण्डं च सूत्रमानाब्दमेव च स व्रजेत् रजकीं योनिं सप्तजन्मसु भारते। मूलप्रकृतिनिन्दां या कुरुते मानवाधमः वेदनिन्दां शास्त्रनिन्दां पुराणानां तथैव च ब्रह्मविष्णुशिवादीनां तथा निन्दापरो जनः। गौरीवाण्यादिदेवीनां तथा निन्दापरो जनः। ते सर्वे निरये यान्ति तस्मिन् कुण्डे भयानके। नातः परतरं कुण्डं दुःखदं तु भविष्यति। तत्र स्थित्वानेककल्पं सर्पयोनिं व्रजेत् पुनः। देवी निन्दापराधस्य प्रायश्चित्तं न विद्यते। स्वदत्तां परदत्तां वा वृत्तिं च सुरविप्रयो। षष्टिवर्षसहस्राणि विट्कुण्डं च प्रयाति सः। तावन्तेव च वर्षाणि विड्भोजी तत्र तिष्ठति। षष्टिवर्षसहस्राणि विट्क्रमिश्च पुनर्भुवि। परकीय तडागे च तडागं यः करोति च उत्सृजेद्दैव दोषेण मूत्रकुण्डं प्रयाति सः। तद्रेणुमानवर्षं च तद्भोजी तत्र तिष्ठति। पुनः पूर्णशताब्दं च स वृषो भारते भवेत्। एकाकीमिष्टमश्नाति श्लेष्मकुण्डं प्रयाति च पूर्णमब्धशतं चैव तद्भोजी तत्र तिष्ठति। तत्र पूर्णशताब्दं च सप्रेतो भारते भवेत्। श्लेष्ममूत्रपरं चैव पूयं भुङ्क्ते तथा शुचिः। पितरं मातरं चैव गुरुं भार्यां सुतं सुतां यो न पुष्णात्यनाथं च गरकुण्डं प्रयाति सः। पूर्णमब्धशतं चैव तद्भोजी तत्र तिष्ठति। ततो व्रजेद्भूतयोनिं शतवर्षं तथा शुचिः। दृष्ट्वा तिथिं वक्रचक्षुः करोति यो हि मानवः। पितृदेवास्तस्य जलं न गृह्णन्ति च पापिनः। यानि कानि च पापानि ब्रह्महत्यादिकानि च इहैव लभते चान्ते दूषिका कुण्डमाव्रजेत्। पूर्णमब्धशतं चैव तद्भोजी तत्र तिष्ठति। ततो व्रजेद्भूतयोनिं शतवर्षं तथा शुचिः। दत्त्वा द्रव्यं च विप्राय चान्यस्मै दीयते यदि स तिष्ठति वसा कुण्डे तद्भोजी शतवत्सरं। कृकलासो भवेत् सोऽपि भारते सप्तजन्मसु। ततो भवेन्महारौद्रो दरिद्रोऽल्पायुरेव च। पुमांसं कामिनी वापि कामिनीं वा पुमानथ या शुक्रं पाययत्येव शुक्रकुण्डं प्रयाति सः। पूर्णमब्धशतं चैव तद्भोजी तत्र तिष्ठति। क्रमयोनिं शताब्दं च व्रजेद्भूत्वा तथा शुचिः। सन्ताड्य च गुरुं विप्रं रक्तपातं च कारयेत्। स च तिष्ठत्यसृक्कुण्डे तद्भोजी शतवत्सरं। ततो लभेद्व्याघ्रजन्म सप्तजन्मसु भारते। तथा शुद्धिमवाप्नोति मानवश्च क्रमेणः। यो श्रुतत्याजगायन्तं भक्तं दृष्ट्वा सगद्गदं। श्रीकृष्णगुणसङ्गीते हसत्येव हि यो नरः। सा वसेद् अश्रुकुण्डे च तद्भोजी शतवर्षकं। ततो भवेच्च चाण्डालस्त्रिजन्मनि तथा शुचिः। करोति सटतां तद्वन्नित्यं सुहृदियो नरः। कुण्डं गात्रमलानां च सप्रयाति शताब्दकं।
तथा स गार्धवीं योनिमवाप्नोति त्रिजन्मनि त्रिजन्मनि च सार्गाली तथा शुद्धो भवेत् ध्रुवम् बधिरं यो हसत्येव निन्दत्येवाभिमानतः सा वसेत् कर्णभिट्कुण्डे तद्भोजी शतवत्सरं ततो भवेत् स बधिरो दरिद्रा सप्तजन्मनि अंगहीनस्तथा शुद्धिं लभेत् ध्रुवम् लोभास्वभरणार्थाय जीवनं हन्ति यो नरः मज्जाकुण्डे वसेत् सोऽपि तद्भोजी लक्षवत्सरं ततो भवेच्च सशको मीनश्च सप्तजन्मसु त्रिजन्मनि वराहश्च कुक्कुटा सप्तजन्मसु एणादयश्च कर्मभ्यस्तथा शुद्धिं लभेत् ध्रुवम् सुकन्यापालनं कृत्वा विक्रीणाति च यो नरः अर्थलोभान् महामूढो मांसकुण्डं प्रयाति सः कन्यालोमप्रमाणाब्दं तद्भोजी तत्र तिष्ठति तस्य दण्डप्रहारं च कुर्वन्ति यमकिङ्करा मांसभारं मूर्ध्नि कृत्वा रक्तभारं लिहेच्छुधा ततो हि भारते पापी कन्या विट्कृमिगो भवेत् 60 वर्षसहस्राणि व्याधश्च सप्तजन्मसु त्रिजन्मनि वराहश्च कुक्कुटा सप्तजन्मसु मण्डूको हि जलौकाश्च सप्तजन्मसु भारते सप्तजन्मसु काकश्च तथा शुद्धिं लभेत् ध्रुवम् व्रतानाम् उपवासानां श्राद्धादीनां च संगमे करोति या क्षौरकर्म सो शुचि सर्वकर्मसु स च तिष्ठति कुण्डे च नखादीनां च सुन्दरी तद्दैव दिनमानाब्दं तद्भोजी दण्डताडितः स केशं पार्थिवं लिङ्गं यो वार्चयति भारते स तिष्ठति केशकुण्डे मृद्रेणुमानवर्षकं तदन्ते यावनीं योनिं प्रयाति हरकोपतः शताब्दात् शुद्धिमाप्नोति राक्षसा स भवेत् ध्रुवम् पितॄणां यो विष्णुपदे पिण्डं नैव ददाति च स च तिष्ठस्थि कुण्डे स्वलोमाब्दं महोल्बणे तथा सुयोनिं सम्प्राप्य कुखञ्जः सप्तजन्मसु भवेन्महादरिद्रश्च तथा शुद्धो हि देहता या सेवते महामूढो गुर्विणीं च सुकामिनीं प्रतप्ते ताम्रकुण्डे च शतवर्षं स तिष्ठति अवीरान्नं च यो भुङ्क्ते ऋतुस्नातान्नमेव च लोहकुण्डे शताब्दं च स च तिष्ठति तप्तके स व्रजे रजकीं योनिं काकानां सप्तजन्मसु महाव्रणी दरिद्रश्च तथा शुद्धो भवेन्नरः यो हि चर्माक्तहस्तेन देवद्रव्यमुपस्पृशेत् शतवर्षप्रमाणं च चर्मकुण्डे स तिष्ठति या शूद्रेणाभ्यनुज्ञातो भुङ्क्ते शूद्रान्नमेव च स च तप्तसुराकुण्डे शताब्दं तिष्ठति द्विजः ततो भवेच्छूद्रयाजी ब्राह्मणा सप्तजन्मसु शूद्रश्राद्धान्नभोजी च तथा शुद्धो भवेत् ध्रुवम् वाग्दुष्टा कटुको वाचा ताडये स्वामिनं सदा तीक्ष्णकण्टककुण्डे स तद्भोजी तत्र तिष्ठति ताडितो यमदूतेन दण्डेन च चतुर्गुणं तथा उच्चैस्रवा सप्तजन्मस्वेव तथा शुचिः विषेण जीवनं यहान्ते निर्दयो यो हि मानवः विषकुण्डे च तद्भोजी सहस्राब्दं च तिष्ठति ततो भवेन्नृघाती च व्रणी च शतजन्मसु सप्तजन्मसु कुष्ठी च तथा शुद्धो भवेत् ध्रुवम् दण्डेन ताडयेद्गां हि वृषं च वृषवाहकः भृत्यद्वारा स्वतन्त्रो वा पुण्यक्षेत्रे च भारते प्रतप्ते तैलकुण्डेऽग्नौ तिष्ठति स्म चतुर्युगम् गवां लोमप्रमाणाब्दं वृषो भवति तत्परं कुन्तेन हन्ति यो जीवं वह्निलोहेन हेलया कुन्तकुण्डे वसेत्सोऽपि वर्षाणामयुतं सति तथा सुयोनिं सम्प्राप्य चोदरे व्याधिसंयुतः जन्मनैकेन क्लेशेन तथा शुद्धो भवेन्नरः यो भुङ्क्ते च वृथा मांसं मांसलोभी द्विजाधमः हरिरनैवेद्यभोजी कृमिकुण्डं प्रयाति सः स्वलोममानवर्षं च तद्भोजी तत्र तिष्ठति ततो भवेन्मिलेच्छजातिस्त्रिजन्मनि ततो द्विजः ब्राह्मणः शूद्रयाजी च शूद्रश्राद्धान्नभोजकः शूद्राणां सबदाही च पूयकुण्डे वसेत् ध्रुवम् यावल्लों प्रमाणाब्दं यमदण्डेन सुब्रते ताडितो यमदूतेन तद्भोजी तत्र तिष्ठति ततो भारतमागत्य च शूद्रा सप्तजन्मसु महारोगी दरिद्रश्च बधिरो मूक एव च
कृष्णं पद्मं च केयस्य तं सर्पं हन्ति यो नरः सलोममानवर्षं च सर्पकुण्डं प्रयाति सः सर्पेण भक्षिता सोऽथ यमदूतेन ताडितः वसेच्च सर्पविद्भोजी तथा सर्पो भवेद्ध्रुवं ततो भवेन्मानवश्च स्वल्पायुर्दद्रुसंयुतः महाक्लेशेन तन्मृत्युः सर्पेण भक्षिता ध्रुवं विधिप्रदत्तजीव्याश्च क्षुद्रजन्तूंश्च हन्ति यः सदंसमुषयो कुण्डे जन्तुमानाब्दमेव च दिवानिशं भक्षितस्तैरनाहारश्च शब्दवान् हस्तपादादिबद्धश्च यमदूतेन ताडितः ततो भवेच्छूद्रजन्तुर्जातिश्च यावनी भवेत् ततो भवेन्मानवश्च सोऽङ्गहीनस्तथा शुचिः यो मूढो मधुमस्नाति हत्वा च मधुमक्षिका सा एव गारले कुण्डे जीवमानाब्दकं वसेत् भक्षितो गरलैर्दग्धो यमदूतेन ताडितः ततो हि मक्षिका जातिस्तथा शुद्धो भवेन्नरः दण्डं करोत्यदण्डे च विप्रे दण्डं करोति च सकुण्डं वज्रदंष्ट्राणां कीटानां याति सत्वरं सतल्लोमप्रमाणाब्दं तत्र तिष्ठत्यहर्निशं शब्दकृद्भक्षितस्तैस्तु यमदूतेन ताडितः करोति रोदनं भद्रे हाहाकारं क्षणे क्षणे पुनः सूकरयोनौ च जायते सप्तजन्मसु त्रिजन्मनि काकयोनौ तथा शुद्धो भवेन्नरः अर्थलोभेन यो मूढा प्रजादण्डं करोति सः वृश्चिकानां च कुण्डं च तल्लोमाब्दं वसेद्ध्रुवं ततो वृश्चिकजातिश्च सप्तजन्मसु भारते ततो नरश्चाङ्गहीनो व्याधिशुद्धो भवेद्ध्रुवं ब्राह्मणा शस्त्रधारी यो अन्येषां धावको भवेत् सन्ध्याहीनश्च यो विप्रो हरिभक्तिविहीनकः स तिष्ठति सुलोमाब्दं कुण्डेषु च सरादिषु विद्यासरादिभिः तथा शुद्धो भवेन्नरः कारागारे सान्धकारे प्रणिहन्ति प्रजाश्च यः प्रमत्ता स्वस्य दोषेण गोलकुण्डं प्रयाति सः सपङ्कतप्ततो याक्तं सान्धकारं भयङ्करं तीक्ष्णदंष्ट्रैश्च कीटैश्च संयुक्तं गोलकुण्डकं कीटैर्विद्धो वसेत् तत्र प्रजालोमाब्दमेव च ततो भवेत् प्रजाभृत्यस्तथा शुद्धो भवेत् क्रमात् सरोवराद उत्थिताश्च नक्रादीन् हन्ति यो नरः नक्रकण्टकमानाब्दं नक्रकुण्डं प्रयाति सः ततो नक्रादिजातीयो भवेन्नक्रादिषु ध्रुवं तथा सद्यो विशुद्धो हि दण्डेनैव पुनः पुनः वक्षाश्रोणिस्तनास्यञ्च यः पश्यति परस्त्रिया कामेन कामको यो हि पुण्यक्षेत्रे च भारते सा वसेत् काककुण्डे च काकैः सञ्चूर्णलोचना तथा सुलोममानाब्दं भवेद्दग्धस्त्रिजन्मनि स्वर्णस्तेयी च यो मूढो भारते सुरविप्रयो स च मन्थानकुण्डे वै सुलोमाब्दं वसेद्ध्रुवम् ताडिते यमदूतेन मन्थानश्छन्नलोचना तद्विड्भोजी च तत्रैव ततश्चान्धस्त्रिजन्मनि सप्तजन्मदरिद्रश्च महाक्रूरश्च पातकी भारते स्वर्णकारश्च स च स्वर्णवणिक्ततः यो भारते ताम्रचौरो लोहचौरश्च सुन्दरी स च लोममानाब्दं बीजकुण्डं प्रयाति सः तत्रैव बीजविड्भोजी बीजैश्च छन्नलोचनः ताडितो यमदूतेन तथा शुद्धो भवेन्नरः भारते देवचौरश्च देवद्रव्यापहारकः सदुस्तरे वज्रकुण्डे सुलोमाब्दं वसेद्ध्रुवं देहदग्धोऽपि तद्वज्रैरनाहारश्च शब्दकृत् ताडितो यमदूतैश्च तथा शुद्धो भवेन्नरः रौप्यगव्यांशुकानां च यश्चौरासुरविप्रयो तप्तपाषाणकुण्डे च स्वलोमाब्दं वसेद्ध्रुवं त्रिजन्मनि च कंसोऽपि श्वेतरूपस्त्रिजन्मनि जन्मैकं श्वेतचिह्नश्च ततोऽन्ये श्वेतपक्षिणः ततो रक्तविकारी च शूली वै मानवो भवेत् सप्तजन्मसु चाल्पायुस्तथा शुद्धो भवेन्नरः रहितं कांस्यमयं पात्रं यो हरेद्देव विप्रयो तीक्ष्णपाषाणकुण्डे च स्वलोमाब्दं वसेन्नरः स भवेदस्वजातिश्च भारते सप्तजन्मसु
ततोऽधिकाङ्गजातिश्च पादरोगी तथा शुचिः पुंश्चल्यन्नं च यो भुङ्क्ते पुंश्चले जीव्यजीविनः सलोममानवर्षं च लालाकुण्डे वसे ध्रुवं ताडितो यमदूतेन तद्भोजी तत्र दुःखितः ततश्चक्षुशूलरोगी तथा शुद्धाक्रमेण सह म्लेच्छसेवीमसि जीवी यो विप्रो भारते भुवि वसे स्वलोममानाब्दं मसे कुण्डे स दुःखभाक् ताडितो यमदूतेन तद्भोजी तत्र तिष्ठति ततस्त्रिजन्मनि भवेत् कृष्णवर्णापशु सति त्रिजन्मनि भवेच्छागा कृष्णवर्णस्त्रिजन्मनि तथा सतालवृक्षश्च तथा शुद्धो भवेन्नरः धान्यादिशस्यं ताम्बूलं यो हरेश्वरविप्रयो आसनं च तथा तल्पं चूर्णकुण्डे प्रयाति सः शताब्दं तत्र निवसेत् यमदूतेन ताडितः ततो भवेन्मे सजाते कुक्कुटश्च त्रिजन्मनि ततो भवेद्वानरश्च काशव्याधियुतो भुवि वंशहीनो दरिद्रश्च स्वल्पायुश्च तथा शुचिः करोति चक्रं विप्राणां हृत्वा द्रव्यं च योजनः सा वसेत् चक्रकुण्डे च शताब्दं दण्डताडितः ततो भवेन्मानवश्च तैलकारस्त्रिजन्मनि व्याधियुक्तो भवेत् रोगी वंशहीनस्तथा शुचिः गोधनेषु च विप्रेषु करोति वक्रतां पुमान् प्रयाति वक्रकुण्डं सा तिष्ठेद् युगशतं सति ततो भवेत् स वक्राङ्गो हीनाङ्गा सप्तजन्मनि दरिद्रो वंशहीनश्च भार्याहीनस्तथा शुचिः ततो भवेत् गृध्रजन्मा त्रिजन्मनि च शूकरः त्रिजन्मनि बिडालश्च मयूरश्च त्रिजन्मनि निषिद्धं कूर्ममांसं च ब्राह्मणो यो हि भक्षति कूर्मकुण्डे वसेत्सोऽपि शताब्दं कूर्मभक्षितः ततो भवेत् कूर्मजन्मा त्रिजन्मनि च शूकरः त्रिजन्मनि बिडालश्च मयूरश्च तथा शुचिः घृतं तैलादिकं चैव यो हरेश्वरविप्रयो स याति ज्वालाकुण्डं च भस्मकुण्डं च पातिके तत्र स्थित्वा शताब्दं च स भवेत् तैलपाचितः सप्तजन्मनि मत्स्यश्च मूषकश्च तथा शुचिः सुगन्धितैलं धात्रीं वा गन्धद्रव्यान्यदेव वा भारते पुण्यवर्षे च यो हरेश्वरविप्रयो सा वसेद्दग्धकुण्डे च भवेद्दग्धो दिवानिशं स्वलोममानवर्षं च ततो दुर्गन्धिको भवेत् दुर्गन्धिका सप्तजन्म मृगा नाभिस्त्रिजन्मनि सप्तजन्मसु मन्थानस्ततो हि मानवो भवेत् बलेनैव छलेनैव हिंसारूपेण वासते बलिष्ठश्च हरेद्भूमिं भारते परपैतृकीम् सा वसेत् तप्तशोचिं च भवेत्तापि दिवानिशं तप्ततैले यथा जीवो दग्धो भवति सन्ततं भस्मसान्न भवत्येव भोगे देही न नश्यति सप्तमन्वन्तरं पापी सन्तप्तस्तत्र तिष्ठति शब्दं करोत्यनाहारो यमदूतेन ताडितः षष्टिवर्षसहस्राणि विक्रमिश्च भवेत्ततः ततो भवेद्भूमिहीनो दरिद्रश्च तथा शुचिः तथा स्वयोनिं सम्प्राप्य शुभं कर्माचरेत् पुनः। जय जय श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितां नवमस्कन्धे नानाकर्म विपाक फलकथनं नाम त्रयस्त्रिंशोऽध्यायः। अथ चतुस्त्रिंशोऽध्यायः विभिन्न पाप कर्म तथा उनके कारण प्राप्त होने वाले नरकों का वर्णन। यम उवाच छिनत्ति जीवं खड्गेन दयाहीना सुदारुणा नरघाते हन्ति नरमर्थलोभेन भारते असिपत्रे वसेष्योऽपि यावद् इन्द्रश्चतुर्दिशं तेषु यो ब्राह्मणान् हन्ते शतमन्वन्तरं वसेत् छिन्नाङ्गासं वसेत्सोऽपि खड्गधारेण सन्ततम् अनाहारा शब्दमुच्चर्य यमदूतेन ताडिता मन्थाना शतजन्मानि शूकरा कुक्कुटा सप्तजन्मानि शृगाला सप्तजन्मसु व्याघ्रश्च सप्तजन्मानि वृकश्चैव त्रिजन्मसु सप्तजन्मसु मण्डूको यमदूतेन ताडिता सा भवेद् भारते वर्षे महिषश्च तथा शुचिः ग्रामाणां नगराणां वा दहनं या करोति च क्षुरधारे वसेष्योऽपि छिन्नाङ्गस्त्रियुगं सति तथा प्रेतो भवेत् सद्यो वह्निवक्त्रो भ्रमन्महीं सप्तजन्मामेध्यभोजी कपोता सप्तजन्मसु ततो भवेन्महाशूली मानवा सप्तजन्मनि सप्तजन्मगलत्कुष्ठी तथा शुद्धो भवेन्नरः परकर्णे मुखं दत्त्वा परनिन्दां करोति यः परदोषे महाश्लाघी देवब्राह्मणनिन्दकः सूचीमुखे वसेष्योऽपि सूचीविद्धो युगत्रयं
ततो भवेद्वृश्चिकश्च सर्पश्च सप्तजन्मसु वज्रकीटा सप्तजन्म भस्मकीटस्तथा परं ततो भवेन्मानवश्च महाव्याधिस्तथा शुचिः गृहीणां च गृहं भित्त्वा वस्तुस्तेयं करोति यः गाश्च छागाश्च मेषाश्च याति गोकामुखे च सा ताडितो यमदूतेन वसेत्तत्र युगत्रयं ततो भवेत् सप्तजन्म गोजातिर्व्याधिसंयुता त्रिजन्मनि मेषजातिश्छागज्जातिस्त्रिजन्मनि ततो भवेन्मानवश्च नित्यरोगी दरिद्रका भार्याहीनो बन्धुहीना संतापी च तथा शुचिः सामान्यद्रव्यचौरश्च याति नक्रमुखं च सः ताडितो यमदूतेन वसेत्तत्राब्धकत्रकयं ततो भवेत् सप्तजन्म गोपतिर्व्याधिसंयुता ततो भवेन्मानवश्च महारोगी तथा शुचिः हन्तिगाश्च गजाश्चैव तुरंगाश्च नगास्तथा स याति गजदंसञ्च महापापी युगत्रयं ताडितो यमदूतेन नागदन्तेन सन्ततम् सा भवेद्गजजातिश्च तुरगश्च त्रिजन्मनि गोजातिर्म्लेच्छजातिश्च तथा शुद्धो भवेन्नरः जलं पिबन्तीं तृष्टां गां वारयति या पुमान् नरकं गोमुखाकारं कृमि तप्तोदकान्वितं तत्र तिष्ठति सन्तप्तो यावन्मन्वन्तरावधि ततो नरोऽपि गोहीनो महारोगी दरिद्रकः सप्तजन्मान्त्यजातिश्च तथा शुद्धो भवेन्नरः गोहत्यां ब्रह्महत्यां च करोति यति देशिकीं यो हि गच्छत्यगम्यां च या स्त्रीहत्यां करोति च भिक्षुहत्यां महापापी भ्रूणहत्यां च भारते कुम्भीपाके वसेष्योऽपि यावदिन्द्रश्चतुर्दश ताडितो यमदूतेन चूर्णमानश्च सन्ततं क्षणं पतति वह्नौ च क्षणं पतति कण्टके क्षणं पतेत्तप्ततैले तप्तो येन क्षणं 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 च तप्तलोहे च क्षणं च तप्तताम्रके गृध्रो जन्मसहस्राणि शतजन्मानि शूकरा काकश्च सप्तजन्मानि सर्पश्च सप्तजन्मसु षष्टिवर्षसहस्राणि विष्ठायां जायते क्रमे नानाजन्मस्य वृषस्तथा कुष्ठे दरिद्रकः सावित्री उवाच विप्रहत्या च गोहत्या किं विधा चातिदैशिकी का वा नृणां गम्या च को वा सन्ध्याविहीनकः अदीक्षिता पुमान् को वा तीर्थप्रतिग्रही द्विजा को वा ग्रामयाजी को वा विप्रोथ देवलः शूद्राणां सूपकारश्च प्रमत्तो वृषलीपतिः एतेषां लक्षणं सर्वं वदवेदविदाम्बर धर्मराज उवाच श्रीकृष्णे च तदर्चायाम् अन्येषां प्रकृतौ सति शिवे च शिवलिङ्गे च सूर्ये सूर्यमणौ तथा गणेशैवाथ दुर्गायाम् एवं सर्वत्र सुन्दरी या करोति भेदबुद्धिं ब्रह्महत्यां लभेत्तुत्सः स्वगुरौ श्रेष्ठदेवे च जन्मदातरि मातरि करोति भेदबुद्धिं यो ब्रह्महत्यां लभेत्तु सः वैष्णवेषु च भक्तेषु ब्राह्मणेषु तिरेषु च करोति भेदबुद्धिं यो ब्रह्महत्यां लभेत्तु सः विप्रपादोदके चैव सालग्रामोदके तथा करोति भेदबुद्धिं यो ब्रह्महत्यां लभेत्तु सः शिवनैवेद्यके चैव हरिनैवेद्यके तथा करोति भेदबुद्धिं यो ब्रह्महत्यां लभेत्तु सः सर्वेश्वरेश्वरे कृष्णे सर्वकारणकारणे सर्वाद्ये सर्वदेवानां सेव्ये सर्वान्तरात्मने मायानेकरूपे वाप्येक एव हि निर्गुणे करोति शेन भेदं यो ब्रह्महत्यां लभेत्तु सः शक्तिभक्ते द्वेषबुद्धिं शक्तिशास्त्रे तथैव च द्वेषं या कुरुते मर्त्यो ब्रह्महत्यां लभेत्तु सः पितृदेवार्चनं यो वा त्यजेद् वेदनिरूपितं या करोति निषिद्धं च ब्रह्महत्यां लभेत्तु सः यो निन्दति ऋषिकेशं तन्मन्त्रोपासकं तथा पवित्राणां पवित्रं च ज्ञानानन्दं सनातनं प्रधानं वैष्णवानां च देवानां सेव्यमीश्वरं ये नार्चयन्ति निन्दन्ति ब्रह्महत्यां लभन्ति ते ये निन्दन्ति महादेवीं कारणं ब्रह्मरूपिणीं सर्वशक्तिस्वरूपां च प्रकृतिं सर्वमातरं सर्वदेवस्वरूपां च सर्वेषां वन्दितां सदा सर्वकारणरूपां च ब्रह्महत्यां लभन्ति ते कृष्णजन्माष्टमीं रामनवमीं च सुपुण्यदां शिवरात्रिं तथा चैकादशीं वारे रविस्तथा पञ्चपर्वाणि पुण्यानि येन कुर्वन्ति मानवा लभन्ति ब्रह्महत्यां ते चाण्डालाधिकपापिनः
अम्बुवाच्याम्भूखननं जलशौचादिकं च ये कुर्वन्ति भारते वर्षे ब्रह्महत्यां लभन्ति ते गुरुञ्च मातरं ताता साध्वीं भार्यां सुतं सुताम् अनिन्द्यां यो न पुष्णाति ब्रह्महत्यां लभेत्तु सः विवाहो यस्य न भवेन्न पश्यति सुतं तु यः हरिभक्तिविहीनो यो ब्रह्महत्यां लभेत्तु सः हरिरनैवेद्यभोजी नित्यं विष्णुं न पूजयेत् पुण्यं पार्थिवलिङ्गं च ब्रह्महासौ प्रकीर्तितः गोप्रहारं प्रकुर्वन्तं दृष्ट्वा यो न निवारयेत् याति गोविप्रयोर्मध्ये गोहत्यां तु लभेत्तु सः दण्डैर्गोस्ताडयेन्मूढो यो विप्रो वृषवाहनः दिने दिने गोवधं च लभते नात्र संशयः ददाति गोभ्य उच्छिष्टं भोजयेत् वृषवाहकं भुनक्ते वृषवाहनं स गोहत्यां लभेत् ध्रुवम्। वृषलीपतिं याजयेद्यो भुङ्क्तेन्नं तस्य यो नरः गोहत्याशतकं सोऽपि लभते नात्र संशयः पादं ददाति वह्नौ योगाश्च पादेन ताडयेत् गेयं विषेदधौताङ्घ्रि स्नात्वा गोवधमाप्नुयात् यो भुङ्क्ते स्निग्धपादेन चेते स्निग्धाङ्घ्रिरेव च सूर्योदये च यो भुङ्क्ते स गोहत्यां लभेत् ध्रुवम् अवीरान्नं च यो भुङ्क्ते योनिजीवस्य च द्विजः यस्त्रिसन्ध्याविहीनश्च गोहत्यां लभते च सा स्वभर्तरि च देवी वा भेदबुद्धिं करोति या कटुक्त्या ताडयेत्कान्तं सा गोहत्यां लभेत् ध्रुवम् गोमार्गवर्जनं कृत्वा ददाति सस्यमेव वा तडागे वा तु दुर्गे वा स गोहत्यां लभेत् ध्रुवम् प्रायश्चित्ते गोवधस्य या करोति व्यतिक्रमम् पुत्रलोभात् अथाज्ञानात् स गोहत्यां लभेत् ध्रुवम् राजके दैविके यत्नात् गोस्वामी गां न रक्षति दुःखं ददाति यो मूढो गोहत्यां स लभेत् ध्रुवम् प्राणिनो लङ्घयेत् यो हि देवार्चामनलं जलं नैवेद्यं पुष्पमन्नं च गोहत्यां लभेत् ध्रुवम् सत्स्वन्नास्तीति यो वादी मिथ्यावादी प्रतारकः देवद्वेषी गुरुद्वेषी च गोहत्यां लभेत् ध्रुवम् देवताप्रतिमां दृष्ट्वा गुरुं वा ब्राह्मणं सति सम्भ्रमान्न नमेत् यो हि स गोहत्यां लभेत् ध्रुवम् न ददात्याशिषं कोपात् प्रणताय च यो द्विजः विद्यार्थिने च विद्यां च स गोहत्यां लभेत् ध्रुवम् गोहत्या विप्रहत्या च कथिता चातिदेशिकी गम्यां स्त्रियं नृणामेव निबोध कथयामि ते स्वस्त्रीगम्या च सर्वेषाम् इति वेदानुशासनम् अगम्या च तदन्या या चेति वेदविदो विदुः सामान्यं कथितं सर्वं विशेषं शृणुसुन्दरी अत्यगम्या हि याश्च निबोध कथयामि ताः शूद्राणां विप्रपत्नी च विप्राणां शूद्रकामिनी अत्यगम्या च निन्द्या च लोके वेदे पतिव्रते शूद्रश्च ब्राह्मणीं गत्वा ब्रह्महत्या शतं लभेत् तत्समं ब्राह्मणी चापि कुम्भीपाकं लभेत् ध्रुवम् शूद्राणां विप्रपत्नी च विप्राणां शूद्रकामिनी यदि शूद्रां व्रजेत् विप्रो वृषलीपतिरेव सः स भ्रष्टो विप्रजातेश्च चाण्डालात् सोऽधमा स्मृतः विष्ठासमश्च तत्पिण्डो मूत्रं तस्य चतुत्तर्पणं न पितॄणां सुराणां च तद्दत्तमुपतिष्ठते कोटिजन्मार्जितं पुण्यं तस्यार्चात् तपसार्जितं द्विजस्य वृषलीलोभान् नश्यत्येव न संशयः ब्राह्मणश्च सुरापीतिर्विड्भोजी वृषलीपतेः तप्तमुद्रादग्धदेहस्तप्तशूलाङ्कितस्तथा हरिवासरभोजी च कुम्भीपाकं व्रजेद्विजः। गुरुपत्नीं राजपत्नीं सपत्नीं मातरं ध्रुवं सुतां पुत्रवधूं श्वश्रुं सगर्भां भगिनीं सतीं सहोदरभ्रातृजायां मातुलानीं पितोप्रसूं मातोप्रसूं तत्स्वसारं भगिनीं भ्रातृकन्यकां शिष्यां शिष्यस्य पत्नीं च भागिनेयस्य कामिनीं भ्रातुः पुत्रप्रियां चैवात्यगम्या आह पद्मजः एता कामेन कान्तायो व्रजेद्वै मानवाधमः समातृगामी वेदेषु ब्रह्महत्या शतं व्रजेत् अकर्मार्होऽप्यसंस्पृश्यो लोके वेदे च निन्दितः स याति कुम्भीपाके च महापापी सुदुष्करे
करोत्य शुद्धां संध्यां वा न संध्यां वा करोति च त्रिसन्ध्यं वर्जयेत् यो वा संध्याहीनश्च स द्विजा वैष्णवं च तथा शैवं शाक्तं सौरं च गाढपं योऽहङ्कारान्न गृह्णाति मन्त्रं सोदीक्षिता स्मृता प्रवाहमवधिं कृत्वा यावद्धस्तचतुष्टयं तत्र नारायणः स्वामी गङ्गागर्भान्तरे वसेत् तत्र नारायणक्षेत्रे मृतो याति हरेपदं वाराणस्यां बदर्यां च गङ्गासागरसङ्गमे पुष्करे हरिहरक्षेत्रे प्रभासे कामरूस्थले हरिद्वारे च केदारे तथा मातृपुरेऽपि च सरस्वती नदीतीरे पुण्ये वृन्दावने वने गोदावर्यां च कौशिक्यां त्रिवेण्यां च हिमाचले एषु तीर्थेषु यो दानं प्रतिगृह्णाति कामतः स च तीर्थप्रतिग्राही कुम्भीपाके प्रयाति सः शूद्रसेवी शूद्रयाजी ग्रामयाजीति कीर्तितः तथा देवोपजीवी च देवला परिकीर्तितः शूद्रपाकोपजीवी या सूपकार इति स्मृतः संध्यापूजनहीनश्च प्रमत्ता पतिता स्मृतः उक्तं सर्वं मया भद्रे लक्षणं वृषलीपते एते महापातकिना कुम्भीपाकं प्रयान्ति ते कुण्डान्यन्यानि ये यान्ति निबोध कथयामि ते। जय जय श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितां नवमस्कन्धे नारायण नारद संवादे सावित्री उपाख्याने नानाकर्म विपाक फल वर्णन नाम चतुस्त्रिंशोऽध्यायः। श्री जगदम्बार्पणम् अस्तु। वीडियो को लाइक शेयर सब्सक्राइब करें। चैनल पे नए हैं तो सब्सक्राइब अवश्य करें और अपने मित्रों को भी चैनल से जोड़ें। भक्ति में कार्य में जो भी आगे हाथ लगाता है उसको भी उसी फल की प्राप्ति होती है जो पाठ करने वाले को फल की प्राप्ति होती है। जय श्री कृष्ण।